नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अमेरिकाराष्ट्रे स्वतन्त्रतायाः 50-उत्तर-200 वार्षिकम् अनुबन्ध्य वर्तमानराष्ट्रपतेः श्री डोनाल्ड ट्रम्प महोदयस्य चित्रमालेखनं कृतस्य सुवर्णनाणकस्य आविष्कारपद्धतिः महान् विवादः जनयति। 24 कैरेट् सुवर्णे निर्मिते नाणके ट्रम्प महोदयः रेसोल्यूट डेस्क इति स्वस्य औद्योगिक आसने तिष्ठन् अस्ति। अमेरिकाराष्ट्रे तेषां नाणके जीवमानस्य राष्ट्रपतेः चित्रं न प्रदर्शयति। विपक्षप्रजातन्त्रसङ्घः एतत् निर्णयं सुशक्तं विरुध्य रङ्गे वर्तते च। जनायत्तराष्ट्रे नेतारः न उत राजानः यगाधिपतयश्च ईदृशरीत्या स्वेषां मुखानि नाणकेषु प्रदर्शयन्ति इति तेषां मतानि। अफ्गानिस्तान् राष्ट्रस्य राजधान्यां काबूल् देशे वर्तमाने आदुरालये अतीतदिने पाकिस्तान् राष्ट्रेण कृते व्योमाक्रमणे 400-नाम् उपरि जनाः मारिताः, 300-नाम् उपरि जनाः व्रणिताश्च इति अफ्गान् सर्वकारः पत्रमाध्यमद्वारा न्यवेदयत्। उन्मादकवस्तुषु आसक्तानां कृतेषु प्रवर्तमाने आदुरालये एव व्योमाक्रमणम् अजायत। आदुरालयस्य 5 अट्टाः परिपूर्णतया स्खलिताः सन्ति। 300-उपरि रोगिणः तत्र आसन् च। बहवः जनाः छिन्नभिन्नानाम् अट्टानाम् अन्तः एव वर्तन्ते। मरणसङ्ख्याश्च अस्मात् परं बहूनि भविष्यन्तीति सर्वकारः पत्रमाध्यमद्वारा न्यवेदयत् च। पाकिस्तान् राष्ट्रं विरुध्य सुशक्तं प्रत्याक्रमणं करिष्यतीति तालिबान् सेना न्यवेदयत् च। धन्यवादः।